नमस्कारः। स्वागतम् अत्र भवतां सर्वेषाम् अस्मिन् संस्कृत वार्ता प्रसारणे। अहमस्मि चन्द्रभूषण झा। सम्प्रति अद्यतनवार्ताः। संसदि तेलंगाना मुजफ्फरनगर महार्घतादीनि विविध प्रकरणानि आश्रित्य संजात कोलाहल कारणात् द्वयोरपि सदनयोः कार्यजातं ह्यः तृतीय दिनेपि बाधितम्। राज्यसभायां बहुजन समाज पार्टीति दलस्य सांसदाः मुजफ्फरनगर शरणार्थी शिविरेषु शिशूनां मृत्युं समालक्ष्य उत्तर प्रदेशे समाजवादी पार्टीति दलस्य प्रशासनस्य निरसनम् अध्यर्थयन्तः कोलाहलं कृतवन्तः। तुमुलध्वनि कोलाहलात् सदनं पूर्वं 12 वादनं यावत्, ततः अपराह्ने 2 वादनं यावत्, अनन्तरं च दिनावधये स्थगितम्। अपरतः लोकसभायाम् अविश्वास प्रस्तावस्य तिस्रः सूचनाः चण्डकोलाहल कारणात् नैव परिचर्चिताः। सदने सुव्यवस्थां सन्धारयितुं लोकसभाध्यक्षया मीरा कुमार महाभागया अनुष्ठिताः समेऽपि प्रयासाः मोघीभूताः। तदनुसार दिनावधये सदनस्य स्थगनम् आपादितवती। सद्यः सम्पन्नेषु दिल्ली विधानसभा निर्वाचनेषु अतितरां भव्य प्रदर्शनानन्तरम् आम आदमी पार्टीति दलेन स्वीयं विजयोत्सवं परिपालयितुं जंतर मंतर स्थले गतदिने एका विशाला जनसभा समायोजिता। कार्यकर्तृभिः इयं जनसभा मतदातृभ्यः तेषां पक्षतः धन्यवाद ज्ञापिका सभारूपेण वर्णिता। श्री अरविंद केजरीवालः न्यगादीत् यत् तदीयं दलं न तावत् पर्यन्तं विजयोत्सवम् अनुष्ठास्यति यावत् पर्यन्तं देशात् भ्रष्टाचरण, निर्धनता, बुभुक्षा प्रभृतयः मूल समस्याः नैव उन्मूलिताः भवन्ति। के सामने, इन पार्टियों के सामने बहुत बेबस महसूस हो रहे थे। जब तक इस देश के अंदर गरीबी रहेगी, जब तक इस देश के अंदर भूखमरी रहेगी, जब तक इस देश के अंदर लोग अशिक्षित रहेंगे, जब तक इस देश के अंदर लोगों को पीने का पानी नहीं मिलेगा, जब तक इस देश के अंदर लोगों को स्वास्थ्य सेवाएं नहीं मिलेगी। मिजोरम राज्ये कांग्रेस पार्टीति दलस्य विधायि दलेन श्री लालथन हावलाः ह्यः नेता चितः। अनेन राज्ये द्वितीयवारं मुख्यमंत्री पदस्य आसन्दिकाम् आरोढुं तस्य मार्गः प्रशस्तः। राज्ये कांग्रेस दलेन 39 स्थानेषु 33 स्थानानि विजितानि। समलैंगिक संबंधापराधस्य कृते आजीवन कारावासं यावत् दण्डविधानस्य संवैधानिक प्रावधानस्य वैधता सर्वोच्च न्यायालयेन भूयोपि प्रमाणीकृता। न्यायमूर्तिः जी.एस. सिंघवी, न्यायमूर्तिः एस.जे. मुखोपाध्यायः इत्यनयोः खण्डपीठेन वर्षचतुष्टयपूर्वं दिल्ली उच्च न्यायालयस्य समलैंगिक संबंधेभ्यः वैधता प्रदानस्य आदेशः निरस्तीकृतः। जम्मू कश्मीर राज्ये श्रीनगरं निक्षा नौगाम उपनगरीय मार्गे एकस्मिन् आतंकवाद्याक्रमणे केन्द्रीयारक्षितारक्षिबलानाम् एकः अधिकारी कालग्रासीभूतः, एको भटश्च आहतः। गतदिने अपराह्ने 3:30 वादने अनभिज्ञातैः भुशुण्डीधारिभिः प्रहरित्वं विदधानः केन्द्रीयारक्षितारक्षिबलानाम् एकः गुल्मः आक्रान्तः। अस्मिन् आक्रमणे एकः सहायकः उपनिरीक्षकः, एको भटश्च व्रणितौ। आतंकवादिनः आक्रमणानन्तरं पुलवामा नगरस्य दिशि पलायितः। व्रणित सहायकः उपनिरीक्षकः सैन्यचिकित्सालयं प्रति नीयमानो दिवङ्गतः। भटस्य स्वास्थ्यदशा स्थिरा वर्तते। न केनापि आतंकवादी संघटनेन अधुनावधि आक्रमणस्य दायित्वम् उररीकृतम्। वित्तमन्त्रिणा पी चिदम्बरम महोदयेन कथितं यत् भारतं वित्तीय विचक्षणतायाः तिरस्कारं नैव विधास्यति। प्रवर्तमाने वित्तीय वर्षे प्रशासनेन सकल स्वदेशीयोत्पादे प्रतिशतं प्रायशः पादोनपञ्चमितस्य वित्तीयापचयस्य लक्ष्यं निर्धारितम् अस्ति। तेन भणितं यत् इतः परं चतुर्थे वर्षे मार्च मासं यावत् अपचयमेनं प्रतिशतम् अंकत्रयं यावत् आनेतुं प्रयतिष्यते। विगत दिवसे श्रीमदाशु कवि सार्वभौम श्रीनिधि स्वामिनां वसुमती शतकस्य रमाभिदया संस्कृत टीकया अथ च तदीयायाः गंगा स्तुतेः राष्ट्रभाषायां परिवर्तनेन क्लिप्तवर्यस्या विशेषाय पद्मश्री रमाकांत शुक्ल महोदयाय कवि कुंजर इति विरुद्धस्य स्थापन पूर्वकम् 1 लक्ष रूप्यकानां पुरस्कारः तस्मै उपायनीकृतः। विल्लूर आशु कवि परिवार संस्थान पक्षतः श्री निधि स्वामिनः 1901 जन्मदिवसे
तिरुपति विद्यापीठस्य आद्य कुलपतिना आचार्येण NS ताताचार्येण अंगवस्त्रपूर्वकम् अयं पुरस्कारः तस्मै सभाजितः। अनेन सहैव सम्पन्नताम् आपनोति संस्कृतवार्ता प्रसारणम् एतत्। श्वः नूतनाः वार्ताः समुपादाय पुनरागमिष्यामः। भवेत् तावत् शुभं मङ्गलम्।